घोररूपं पञ्च इन्द्रियतारकम् शिवाभरणं घोररूपं पञ्च इन्द्रियतारकम् नित्यं जाग्रत्स्थिते निष्ठं नागनागम् आश्रयेऽहं नित्यं जाग्रत्स्थिते निष्ठं नागनागम् आश्रयेऽहं नागनागम् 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 आश्रयेऽहम्
शिवाभरणं घोररूपं पञ्च इन्द्रियतारकम् नित्यं जाग्रस्थिते निष्ठं नागनागम् आश्रयेऽहं नित्यं जाग्रस्थिते निष्ठं नागनागम् आश्रयेऽहं नागनागं नागनागं नागनागम् आश्रयेऽहं नागनागं नागनागं नागनागम् आश्रयेऽहं नागनागं नागनागं नागनागम् आश्रयेऽहं नागनागं नागनागं नागनागम् आश्रयेऽहम् दोषहरणं कीर्तिकरणं वित्तकल्मषनाशकम् दोषहरणं कीर्तिकरणं वित्तकल्मषनाशकम् अर्थदेहमङ्गलं नागनागम् आश्रयेऽहम् अर्थदेहमङ्गलं नागनागम् आश्रयेऽहं नागनागं नागनागं नागनागम् आश्रयेऽहं नागनागं नागनागं नागनागम् आश्रयेऽहं नागनागं नागनागं नागनागम् आश्रयेऽहं नागनागं नागनागं नागनागम् आश्रयेऽहम् सर्वरोगनिवारकं कुटुम्बभाग्यदायकं सर्वरोगनिवारकं कुटुम्बभाग्यदायकं गर्भसूतिरक्षकं नागनागम् आश्रयेऽहं गर्भसूतिरक्षकं नागनागम् आश्रयेऽहं नागनागं नागनागं नागनागम् आश्रयेऽहं नागनागं नागनागं नागनागम् आश्रयेऽहं नागनागं नागनागं नागनागम् आश्रयेऽहं नागनागं नागनागं नागनागम् आश्रयेऽहम् पातालं स्वर्गमर्त्यं त्रैलोकवासिनं पातालं स्वर्गमर्त्यं त्रैलोकवासिनं क्षेत्रपालभुजङ्गेशं नागनागम् आश्रयेऽहं क्षेत्रपालभुजङ्गेशं नागनागम् आश्रयेऽहं नागनागं नागनागं नागनागम् आश्रयेऽहं नागनागं नागनागं नागनागम् आश्रयेऽहं
तारकम् शिवाभरणं घोररूपं पञ्च इन्द्रियतारकम् नित्यं जाग्रस्थिते निष्ठं नागनागम् आश्रयेऽहं नित्यं जाग्रस्थिते निष्ठं नागनागम् आश्रयेऽहं नागनागं नागनागं नागनागम् आश्रयेऽहं नागनागं नागनागं
नागदायकम् गर्भसूतिरक्षकम् नागनागम् आश्रयेऽहम् गर्भसूतिरक्षकम् नागनागम् आश्रयेऽहम् नागनागम् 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 आश्रयेऽहम् नागनागम् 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 आश्रयेऽहम् नागनागम् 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 आश्रयेऽहम् नागनागम् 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 आश्रयेऽहम् पातालं स्वर्गमर्त्यं त्रैलोकवासिनं पातालं स्वर्गमर्त्यं त्रैलोकवासिनं क्षेत्रपालभुजङ्गेशं नागनागम् आश्रयेऽहं क्षेत्रपालभुजङ्गेशं नागनागम् आश्रयेऽहं नागनागम् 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 आश्रयेऽहं नागनागम् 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 आश्रयेऽहं नागनागम् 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 आश्रयेऽहं नागनागम् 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 आश्रयेऽहम् शिवाभरणं घोररूपं पञ्च इन्द्रियतारकम् शिवाभरणं घोररूपं पञ्च इन्द्रियतारकम् नित्यं जाग्रस्थिते निष्ठं नागनागम् आश्रयेऽहं नित्यं जाग्रस्थिते निष्ठं नागनागम् आश्रयेऽहं नागनागम् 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 आश्रयेऽहं नागनागम् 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 आश्रयेऽहं नागनागम् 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 आश्रयेऽहं नागनागम् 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 आश्रयेऽहम्
नागनागम् आश्रयेऽहं क्षेत्रपालभुजङ्गेशं नागनागम् आश्रयेऽहं नागनागं नागनागं नागनागम् आश्रयेऽहं नागनागं नागनागं नागनागम् आश्रयेऽहं नागनागं नागनागं नागनागम् आश्रयेऽहं नागनागं नागनागं नागनागम् आश्रयेऽहम् शिवाभरणं घोररूपं पञ्च इन्द्रियतारकम् शिवाभरणं घोररूपं पञ्च इन्द्रियतारकम् नित्यं जाग्रस्थिते निष्ठं नागनागम् आश्रयेऽहं नित्यं जाग्रस्थिते निष्ठं